पंचमुख हनुमत कवचम। पंचमुखी हनुमान कवच सभी प्रकार के अनिष्ट को दूर करने वाला है इसके नियमित पाठ से सभी प्रकार के रोग और कष्ट दूर होते हैं पंचमुखी श्री हनुमान जी का चित्र यदि घर के प्रवेश द्वार पर लगाया जाए तो बड़ा ही मंगलकारी होता है और श्री हनुमान जी की कृपा प्राप्त होती है भक्तजनों आइए पंचमुखी श्री हनुमान जी के कवच का पाठ करते हैं गरुण उच अनम प्रवक्ष्याणु सर्वांग सुंदरम येन देव ध्यान हनुमत प्रिय पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्टाकरालवदनं भ्रिकुटी कुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारिसिंहं महाद्भुतम् अत्युग्रते वपुषं भीषणं भयनाशनम् पश्यमं गारुडं वक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरम् सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पाताल सिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान् शरणं तत्स्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रम् हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशं कुशपर्वतं मुष्टिं कौमोदकी वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनि पुङ्गवम् जालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरं धरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् हनुमद्विश्वतोमुखम् पञ्चास्यमच्युतमनेकविचित्रवर्णम् वक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटैरूपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहम् सर्वशत्रुहरं परं शत्रुसंहार माम्रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता कवचं पठित्वा तु पठे पठेन्नरः एकवारं जपे स्तोत्रं सर्वशत्रु निवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्र त्रिवारं च नित्यं सर्वसम्पत्करं शुभम् चतुर्वार नित्यं सर्वरोगनिवारणम् पञ्चवारं पठे नित्यं सर्वलोकवशङ्करम् षट्वारं च पठे नित्यं सर्वदेववशङ्करम् सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् अष्टकामार्थसिद्धिदम् नववारं नववारम् पठेन् नित्यम् राजभोगं वाप्नुयात् दशवारं पठेन् नित्यम् त्रैलोक्यज्ञानदर्शनम् वृत्तिं पठेन् नित्यम् ध्रुवम् कवचस्मरणेनैव महाबलं वाप्नुयात् इति पण्डितशिवदत्तमिश्रशास्त्रि विरच